प्रणमामि महोदयः। प्रणमामि महोदयः। प्रणमामि महोदयः। प्रणमामि आचार्य। महोदयः भवतां म्यूट् अस्ति इदानीं। आचार्याः भवतः म्यूट् अस्ति, अतः ध्वनिः न आगच्छति। प्रारम्भं कुर्मः महोदयः। एकादश जनाः आगतवन्तः। आं महोदय। आं प्रारम्भं करोमि महोदय इदानीम्। आं ध्वनिः आयाति महोदय, किञ्चित् न्यूनेन एव। आम् आयाति महोदय इदानीं। प्रारम्भं करोमि सम्प्रति। साहित्यशास्त्रस्य अस्मिन् दशरूपकरहस्योद्घाटनवर्गे भवतां सर्वेषां संस्कृतानुरागिणाम् अस्मिन् वर्गे स्वागतं। पुनः भवद्भ्यः सर्वेभ्यः संस्कृतानुरागिभ्यः गुरुभ्यश्च नमस्कारः। इदानीं अस्य वर्गस्य प्रारम्भे अहम् अद्यतनं मङ्गलाचरणं कर्तुं श्रीमतीं डॉक्टर रूबी महोदयां सादरं निवेदयामि। एताः महोदयाः सम्प्रति रांच्याम् एकस्मिन् विद्यालये संस्कृतशिक्षिकारूपेण कार्यं कुर्वत्यः सन्ति। इदानीम् अहं मङ्गलाचरणार्थं निवेदयामि। महोदयाः। आं सर्वेभ्यो नमो नमः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदाम् जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् बुद्धिप्रदां शारदाम्। सर्वेभ्यो नमो नमः। धन्यवादाः महोदयाः। इदानीं
अस्य 10 रूप्यक रहस्योद्घाटनवर्गस्य प्रारम्भे अहं व्याख्यानस्य प्रारम्भे अद्यतनव्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं प्रार्थयामि। महोदयाः। शोभनम्। रूबी महोदय सम्यक् रूपेण मङ्गलाचरणं कृतं, परन्तु एकां वार्तां वक्तुम् इच्छामि यत् यदा लोकानाम् उच्चारणं भवेत् तर्हि मध्ये सन्धिविच्छेदः न भवेत्। सा सम्यक् कृतवती, परन्तु एकस्मिन् स्थले मया ध्यानं दत्तं, परमाम् आद्याम् इत्थं भवेत्। वस्तुतः अयं श्लोकः तत्र सन्धिविच्छेदः न भवेत्। परमाम् आद्यं तु अस्ति, सन्धिविच्छेदः भविष्यति, परन्तु तत्र तु सन्धिः अस्ति, परमाम् आद्यम् इत्थं भविष्यति। तर्हि सम्यक् एव आसीत्। भवतु, अग्रे भवामः। रसविवेचनं जायमानमस्ति। अधुना धनञ्जयेन उक्तं यत् विकास विस्तर क्षोभ विक्षेप रूपेण चत्वारः एव एतादृशाः भावाः भवन्ति। अतएव चत्वारः रसाः जायन्ते, क्रमशः श्रृंगार वीर बीभत्स रौद्रः। पुनश्च एतैः चतुर्भिः क्रमशः हास्याद्भुत भय करुणादीनां करुणानां उत्पत्तिः जायते। अतएव केवलम् अष्ट एव रसाः भविष्यन्ति नाट्ये। पूर्वमपि अनेन उक्तमस्ति यत् नाट्ये अष्ट एव रसाः भवन्ति, परन्तु शान्तरसः अपि भवति इति धनञ्जयः अपि स्वीकरोति। महोदय भवतां म्यूट् जातम् इदानीं। परन्तु नाट्ये शान्तरसः न भवेत् इति तेन उक्तमस्ति। परन्तु शान्तरसः यदि भवति काव्येषु तर्हि शान्तरसस्य किं सूत्रम्? एतस्मिन् विषये अत्र उक्तमस्ति, समप्रकर्षो निर्वाच्यो मुदितादेस्तदात्मता। समप्रकर्षो निर्वाच्यो मुदितादेस्तदात्मता। समप्रकर्षः अनिर्वाच्य, समस्य यः प्रकर्षः भवति, उत्कृष्टता भवति, सः अनिर्वाच्य। तस्य सः कीदृशः भवति इदं वक्तुं न शक्यते। यतोहि एषः भावः यस्य मनसि भवति सः तु निर्वेदयुक्तः भवति। सः वैराग्ययुक्तः भवति। यः वैरागी अस्ति सः कथं कथयिष्यति यत् मम मनसि एतादृशः अनुभवः जातः इति। अतएव प्रतीयते यत् धनञ्जयः कथयति यत् समप्रकर्षः अनिर्वाच्यः, परन्तु तस्य ज्ञानं भवितुमर्हति। एतदर्थम् अत्र अस्ति मुदितादेस्तदात्मता। मुदितादेः तत् आत्मता। तत् यानी समस्य आत्मता, आत्मभावः केन प्रतीयते? अत्र उच्यते यत् मुदितादि रूपेण। मुदितादेः यदि वयं स्मरामः, योगसूत्रे एकं सूत्रम् आसीत्,
मैत्री करुणा मुदितोपेक्षाणां सुख दुःखातः चित्त प्रसादनम इत्थम किमपि आसीत्। तर्हि तत्र मैत्री करुणा मुदिता मया उक्तमासीत् विस्मरणं जातम्। तर्हि इत्थं अत्र भवेत् किञ्चित् उपेक्षा आचार्य मैत्री करुणा मुदितोपेक्षाणां सुख दुःखातः चित्त प्रसादनम् अग्रे मैत्री करुणा मुदितो अग्रे अस्ति किञ्चित् चित्त प्रसादनम् इत्थमस्ति। भवतु तस्य आवश्यकता नास्ति अत्र, परन्तु तत्र चत्वारः भावाः सन्ति। ते चत्वारः भावाः शमे भवन्ति। शम मध्ये एते चत्वारः भावाः भवन्ति। ते भावाः आत्मनि जायन्ते। अत एव शमः यः अस्ति सः अनिर्वाच्यः। शमस्य प्रकर्षः यः अस्ति सः अनिर्वाच्यः, परन्तु तस्य ज्ञानं तु जायते। कथं ज्ञानं जायते? मुदितादेः आत्मत्वात्। मुदिता इत्यादयः भावः आत्मनि जायन्ते। तेन अस्य प्रतीतिः भवति यत् शमः अपि कोऽपि स्थायी भावः अस्ति येन शान्तरसस्य उत्पत्तिः भवति इति। भवतु अग्रे भवामः। शान्तरस विषये अनेन विस्तरेण किमपि नोक्तमस्ति। अधुना अत्र लिखितमस्ति प्रकरणेनोपसंहारः प्रतिपाद्यते। अस्य प्रकरणस्य उपसंहारः क्रियते। कथं रसस्य प्रतीतिः भवति इति एतस्मिन् विषये धनञ्जयः किं कथयति, रसस्य प्रतीतिः कथं भवेत्। तर्हि अत्र अन्ते उक्तमस्ति यत् पदार्थैरिन्दु निर्वेद रोमाञ्चादि स्वरूपकैः काव्यात् विभाव संचार्य अनुभाव प्रख्यतां गतैः भावितः स्वदते स्थायी रसः स परिकीर्तितः। भावितः स्वदते स्थायी स्वदते पुनः रसः स परिकीर्तितः। स एव रसः स्थायी भावः रसः परिकीर्तितः। यः स्वदते तस्य आस्वादः क्रियते। अर्थात स्थायी भावः यः आस्वाद्यो जायते तदा सः रस रूपेण परिकीर्तितो जायते। सः केन प्रकारेण? भावितः, भावयुक्तः। कई भावैः भावितः तस्मिन् विषये उपरि उक्तमस्ति पदार्थैरिन्दु निर्वेद रोमाञ्चादि स्वरूपकैः काव्यात् विभाव संचार्य अनुभाव प्रख्यतां गतः। काव्यात् पदार्थै, काव्यस्य पदार्थै, काव्ये सो पदानि भवन्ति। पदानि अर्थयुक्तानि जायन्ते। अतएव काव्येषु ये पदार्थाः भवन्ति ते कीदृशाः भवन्ति? तत्र उक्तमस्ति यत् इन्दुः निर्वेदः रोमाञ्चादि स्वरूपकः। इन्दु रूपेण, निर्वेद रूपेण, रोमाञ्चादि रूपेण च तस्य स्वरूपस्य ज्ञानं जायते। ते एव इन्दु निर्वेद रोमाञ्चादयः किमुच्यन्ते? तत्र अस्ति विभाव संचार्यानुभाव प्रख्यातां गतै। एते एव इन्दुः विभावः, निर्वेदः संचारी भावः, पुनश्च रोमाञ्चादयः अनुभावः। तर्हि अनेन एते प्रख्यातां प्राप्ताः सन्ति।
प्रख्याताम् अर्थात् प्रसिद्धि तर्हि अनेन प्रसिद्धिः जायते। अत्र केवलं वस्तुत्रयस्य उल्लेखः कृतः अस्ति, इन्दुः, निर्वेदः, रोमाञ्चं च। वस्तुतः लक्षणरूपेण अत्र अस्ति। उपलक्षणरूपेण इन्दुः अर्थात् शृङ्गाररसस्य कृते इन्दुः विभावरूपेण भवितुमर्हति, चन्द्रः विभावरूपेण भवितुमर्हति। पुनश्च निर्वेदः अपि सञ्चारी भावरूपेण अस्ति। 33 ये व्यभिचारी भावाः सन्ति, तत्र प्रथमः एव सञ्चारी भावः अस्ति निर्वेदः। इत्थम् उपलक्षणरूपेण केवलं निर्वेद इत्यस्य उल्लेखः अस्ति। तथैव अनुभावस्य विवेचनं कर्तुं धनञ्जयेन केवलम् एकस्य अनुभावस्य रोमाञ्चस्य उल्लेखः कृतः अस्ति। तर्हि उपलक्षणरूपेण एते त्रयः विषयाः सन्ति, परन्तु इत्थं नास्ति यत् केवलम् इन्दुः एव विभावः भवति, निर्वेदः एव सञ्चारी भावः व्यभिचारी भावः भवति, अथवा रोमाञ्चम् एव केवलम् अनुभावरूपेण भवति। न, इत्थम् एते भावाः ये भवन्ति ते क्रमशः विभाव, व्यभिचारी भाव, अनुभाव रूपेण उच्यन्ते। तैः त्रिभिः भावैः भावितः। अधुना तृतीय पंक्तौ यः भावितः शब्दः अस्ति सः अत्र आगमिष्यति, यत् एतैः त्रिभिः भावैः भावितः भावयुक्तो भूत्वा स्थायी स्वदते। स्थायी भावस्य आस्वादः क्रियते, यः स्थायी भावः एव रसः परिकीर्तितः अस्ति, सः रसरूपेण परिकीर्तितो जायते। अतएव काव्येषु ये पदार्थाः भवन्ति तेषु पदार्थेषु मध्ये इन्दुवत् केचन भावाः भवन्ति, निर्वेदवत् केचन भावाः भवन्ति, अरोमाञ्चवत् च केचन भावाः भवन्ति। इन्दुवत् ये भावाः भवन्ति ते एव विभावाः उच्यन्ते। निर्वेदवत् ये भावाः भवन्ति ते व्यभिचारिणः सञ्चारिणः वा उच्यन्ते। इत्थमेव रोमाञ्चादयः ये भावाः भवन्ति ते अनुभावरूपेण भवन्ति। इत्थम् एतैः प्रख्यातां गतैः एतैः प्रसिद्धिं प्राप्तैः पदार्थः काव्यस्य पदार्थैः भावितः, काव्यस्य पदार्थद्वारा भावितः स्थायी भावः स्वदते आस्वादयुक्तः भाव भवति, स एव रसः परिकीर्तितः जायते। अर्थात स्थायी भावः एव रसः परिकीर्त्यते। परन्तु अत्र ध्यानं भवेत् यत् एषः भावितः इति शब्दं कथयति। व्यक्तः सतैर्व्यभावाद्यैः स्थायी भावो रसः स्मृतः इत्यादि रूपेण ये मम्मटादिना यदुक्तमस्ति तत्र व्यक्तः भवति। अर्थात् तत्र अभिनवगुप्तदृष्ट्या यः सिद्धान्तः अस्ति तस्य विवेचनम् अस्ति, परन्तु एषः व्यक्तः इति शब्दं न स्वीकरोति, केवलं सामान्य रूपेण भावितः। भावितः अर्थात् भावैः भावितः। यद्यपि भट्टलोल्लटस्य यः सिद्धान्तः अस्ति उत्पत्तिवादः तेन एषः प्रेरितः अस्ति, तथापि उत्पत्तिः इति शब्दमपि न कथयति, अनुमितिः इति शब्दमपि न कथयति, अपितु एषः केवलं भावितः इति शब्दं कथयति। अर्थात् भावयुक्तः भूत्वा एते यदा त्रयः भावाः मिलन्ति तदा स्थायी भावः एव आस्वादित्वं प्राप्य रसतां प्राप्नोति इति। अभवत्? अग्रे भवामः।
अग्रे अस्ति लक्षणैक्यं विभावैक्यात् भेदात् रसभावयोः। अत्र धनञ्जय कथयति कि लक्षणैक्यं यदि विभावानाम् अनुभावानां व्यभिचारी भावानाम् अपि च विस्तरेण लक्षणं करणीयम् अस्ति, परन्तु एषः कथयति यत् सर्वत्रापि ऐक्यं प्रतीयते, अतएव विभावैक्यात् भवेत्, विभावैक्यात् अभेदात् विभावानाम् ऐक्यात्, ऐक्यभाव, विभावेषु ऐक्यभावः अस्ति, अर्थात एते सर्वेपि ये भावाः सन्ति विभाव रूपेण, व्यभिचारी भाव रूपेण अथवा स्थायी भाव रूपेण, अनुभाव रूपेण, तेषां सर्वेषां मध्ये यदा ऐक्यं भवति, यदि ऐक्यं न भविष्यति तदा न भविष्यति। यदि आलम्बन विभाव श्रृंगारस्य भवेत्, उद्दीपन विभाव वीरस्य भवेत्, तदा न भविष्यति। आलम्बन विभाव उद्दीपन विभावश्च श्रृंगारस्य अस्ति, पुनश्च व्यभिचारी भाव कस्यापि अन्यस्य अस्ति, पुनश्च अनुभावः कस्यापि अन्यस्य अस्ति, कथं भविष्यति? तर्हि सर्वत्रापि त्रयाणां मध्ये ऐक्यं भवेत्, तदा एव रसस्य प्राप्तिः भवति। अतएव अत्र सर्वत्र लक्षणेषु ऐक्यं प्रतीयते, अतएव अस्य भिन्नतया विवेचनम् एषः न करोति। यद्यपि तेन तु 33 विभावानां भिन्नतया लक्षणं तु कृतम् अस्ति एव। अस्तु, तर्हि अनेन प्रकारेण इदं प्रकरणं समाप्तं, यत् रसप्रकरणं कथं रसस्य प्रतीतिः जायते तस्य विवेचनं दशरूपकानुसारं सञ्जातम्। अधुना अग्रे ये 8 अथवा 9 रसाः जाताः, तेषां भिन्न भिन्नतया विवेचनम् अग्रे कृतमस्ति धनञ्जयेन। परन्तु रसप्रकरणम् अत्र समाप्तं, यत् कथं रसस्य उत्पत्तिः भवति, रसः आस्वाद्यत्वं कथं प्राप्नोति इत्यस्य विषयस्य अधुना पर्यन्तं समापनं जातमिति। अतएव धनिकेन उक्तमासीत् यत् प्रकरणस्य समाप्तिः जायमानमस्ति, तत्र इत्थम् उक्त्वा प्रकरणस्य समाप्तिः। परन्तु प्रकरणस्य समाप्तिः अर्थात् शृङ्गारादयः अपि तु रसाः एव सन्ति, परन्तु सः भिन्नतया, यत् अधुना रसस्य निरूपणं जातं, रसस्य स्वरूपादिकं स्पष्टम् अभवत्। अधुना एते रसाः विविधाः भवन्ति, तेषाम् एकैकशः प्रतिपादनं भविष्यति। अस्तु, तर्हि अग्रे अस्ति कः भवति शृङ्गाररसः। अत्र उच्यते रम्य देश कला काल वेश भोगादि सेवनैः प्रमोदात्मा रतिः सैव यूनोरन्योन्य रक्तयोः प्रहिष्यमाणा शृङ्गारो मधुरांग विचेष्टितैः। उपविशतु भो। तत्र शृङ्गारे किं भवति? रम्य देश कला काल वेश भोगादि सेवनैः प्रमोदात्मा। यस्य पार्श्वे एव प्रमोदः अस्ति सः कथं करिष्यति? सर्वदैव प्रमोदात्मा अस्ति। यम् उद्देश्य अहं कथयामि, सा तु ज्ञातवती एव। अत्रापि महोदया उपविष्टा अस्ति, सापि हास्यं करोति। अस्तु, तर्हि रम्य देश
कला काल वेश भोगादि सेवनै रम्यम रम्य प्रदेश देश रम्या कला सर्वं रम्यम पुनश्च कालः अपि समयः अपि वेशः अपि भोगः अपि तर्हि इत्येतेषां सेवनैः यदा रतेः आत्मनि प्रमोदः जायते सा प्रमोदात्मिका रतिः यूनोः अन्योन्य रक्तयो यूनो अर्थात युवकयोः बालकयोः न वृद्धयोः न अपितु यूनोः कृते सर्वत्रापि कामशास्त्रादिषु अस्य उल्लेखः कृतः अस्ति यत् रतिभावः यूनोः मध्ये भवति अन्यथा रतिभासः शृङ्गाराभासः भविष्यति तत्र युवकयोः एव भवेत् इत्येव विवेचनं सर्वत्रापि प्राप्यते अत्रापि धनञ्जयः कथयति यत् यूनोः अन्योन्य रक्तयोः परस्परम् अभिरक्तयोः एकः इच्छति अपरः नेच्छति तदापि न भविष्यति द्वावपि परस्परम् अनुरक्तावस्थायां भवेयुः तदा एव अत्र एकः विशिष्टः विषयः दत्तः अस्ति धनञ्जयेन प्रमोदात्मा वस्तुतः एषः विषयः एषः सिद्धान्तः केवलं धनञ्जयस्य नास्ति अस्माकं संस्कृतौ एषः विषयः प्रतिपादितः अस्ति वात्स्यायनः अपि कथयति यत् कामभाव विषये सः प्रतिपादयति यत् मनः प्रभवः कामः पुनश्च कामेन किं भवति तर्हि सः प्रतिपादयति मनस्तुष्टिः इति अत एव प्रमोदात्मा आत्मनि प्रमोद भावः भवेत् यदा आत्मनि संतुष्टि भवति मनसि वा संतुष्टि भवति तदा एव रतिभावः तदा एव शृङ्गारः अधुना तुलनां करोतु पाश्चात्य जगति एतस्मिन् विषये किम् उक्तमस्ति पाश्चात्याः कथयन्ति फिजिकल एपिटाइट इति शारीरिकी क्षुधा इति अस्माकं संस्कृतौ एषः विषयः शारीरिकी क्षुधा नोक्ता अस्ति अपितु प्रमोदात्मा आत्मनि यदि प्रमोदः नास्ति तदा सः शृङ्गारः नास्ति अतएव मनस्तुष्टिः भवेत् यतोहि कामः मनः प्रभवः भवति मनसि कामः कामस्य उत्पत्तिः भवति अतएव कामदेवः अनङ्गः तस्य पार्श्वे अङ्गस्य अभावः अस्ति इत्थम् उक्तमस्ति अस्माकं संस्कृतौ अस्तु पुनः एकवारं पश्यामः रम्य देश कला काल वेश भोगादि सेवनैः एतैः भावैः यदा यूनोः मध्ये सेवनं जायते तदा एव रत्युत्पत्तिः भवति तस्मिन् समये द्वयोः मध्ये अनुरक्तता भवेत् परस्परम् एकस्य द्वितीयं प्रति अनुराग भावः भवेत् तदा एव
सः रति श्रृंगारः भवितुमर्हति। पुनश्च अग्रे उक्तमस्ति प्रहृष्यमाणः श्रृंगारो मधुरांग विचेष्टितैः। तस्य स्पष्टीकरणं कुर्वता धनञ्जयेन उक्तमस्ति यत् प्रहृष्यमाणः तस्मिन् समये प्रहर्षः भवेत्, मनसि हर्षस्यानुभूतिः भवेत् तदा, अतएव प्रहृष्यमाणः। पुनश्च मधुरांग विचेष्टितैः, अंगेषु मधुर भावः यदि भवेत् तैः विचेष्टितैः श्रृंगारः जायते। अतएव श्रृंगार विषये धनञ्जयेन यदुक्तमस्ति सः विषयः अस्माकं भरतादिषु वात्स्यायनादिषु शास्त्रेषु यदुक्तमस्ति स एव भावः अत्र श्रृंगार विषये धनञ्जयेनापि प्रतिपादितः अस्ति। पुनः पश्यामः एकवारं पूर्णं। रम्य देश कला काल, रम्यं रम्यः देशः, रम्या कला, कलाः कति उक्ताः सन्ति? चतुष्षष्टिः महोदय। चतुष्षष्टिः। तत्र वात्स्यायनेन सर्वप्रथमं चतुष्षष्टिकलानां विवेचनं कृतमस्ति। तत्र तेन चतुष्षष्टिकलानां विवेचनम् उल्लेखः कृतः अस्ति, परन्तु तत्रैव सः भिन्नतया पुनः चतुष्षष्टिकलानाम् उल्लेखः कृतः अस्ति। अतएव यदि योजनं कुर्मः तर्हि 28,000 तत्र उल्लेखः अस्ति, परन्तु सः तेषां नामकरणं न कृतवान् अस्ति, केवलं चतुष्षष्टिकलानां तेन नामकरणं कृतमस्ति। परन्तु अग्रे गत्वा अनेके शास्त्रकाराः, एतस्मिन् विषये अस्माभिः रांची विश्वविद्यालये एका संगोष्ठी कृता अपि आसीत्। तर्हि कलानां विवेचनम् अतीव महत्वपूर्णम् अस्ति। तर्हि एताः याः कलाः सन्ति तया युक्तः भवेत् युवकः युवती वा। तर्हि रम्य देश कला काल समयः अपि उचितः भवेत्, समयः उचितः भवेत्। पुनः एकवारं कथयामि, यथा यदि दशरथस्य जनकस्य वा श्मशानघाटे शवः अस्ति, तस्मिन् काले राम सीता द्वयोः मध्ये कथं महोदयः भवतां म्यूट् जातम् इदानीं। सः तादृश एव मध्ये एका दूरवाणी आगच्छति स्म, मध्ये मध्ये कं भवति भवेत्। पुनश्च तस्मिन् समये भोगस्य या स्थितिः स्यात् सा स्थितिः अपि युक्ता भवेत्, उपयुक्ता भवेत्। एतैः सेवितो भूत्वा प्रमोदात्मा रतिः यूनोः मध्ये, युवक युवत्योः मध्ये अन्योन्यारक्तयोः परस्परं यदा द्वावपि अनुरक्तौ भवतः सैव सा एव रति प्रहृष्यमाणा श्रृंगारो मधुरांग विचेष्टितैः। प्रहृष्टं यदा मनः भवति तदा प्रहृष्यमाणः श्रृंगारः मधुर अंग विचेष्टितैः, मधुरांगैः चेष्टा यथा भवति तथा विचेष्टितैः एषः श्रृंगारः जायते। भवतु
किञ्चित् अधिकम् अत्र प्रतिपाद्यं नास्ति। प्रतिपाद्यं तु बहु अस्ति। एकैकस्य विषयस्य प्रतिपादनं यदि वयं कुर्मः तदा विस्तरेण एकैकस्य यत्र अत्र यथा उक्तमस्ति देश कला काल वेश भोग इत्यादीनां सर्वेषां धनिकेन विस्तरेण एतेषां सर्वेषां विवेचनं भिन्न भिन्नतया कृतमस्ति। तेन गत्वा तस्य प्रतिपादनं भवितुम् अर्हति। परन्तु अत्र संक्षेपेण शृङ्गाररसस्य विवेचनं जातम्। अग्रे उक्तमस्ति ये सत्त्वजा स्थायिन एव चाष्टौ त्रिंशत्त्रयो ये व्यभिचारिणश्च एकोनपञ्चाशदमीः भावा युक्त्या निबद्धा परिपोषयन्ति आलस्य मौघ्र्यं मरणं जुगुप्सा तस्याश्रयाद्वैतविरुद्धमिष्टम्। केवलम् एतावदेव शृङ्गाररसस्य विवेचनं कृत्वा अग्रे धनञ्जयः कथयति यत् ये सत्त्वजाः स्थायिनः एव चाष्टौ त्रिंशत्त्रयो ये व्यभिचारिणश्च। सत्त्वजा सत्त्वगुणाः अष्ट, तर्हि अष्ट सत्त्वगुणाः पुनश्च स्थायिनः अष्ट, तर्हि द्वावपि अष्टौ अष्टौ, पुनश्च व्यभिचारिणः त्रयस्त्रिंशत्, त्रिंशत्त्रयः, त्रिंशत्त्रयश्च अर्थात् त्रयस्त्रिंशत् छन्द दृष्ट्या अनेन त्रिंशत्त्रयः इति उक्तमस्ति। तर्हि इत्थं त्रयस्त्रिंशत् व्यभिचारिणः, तर्हि अष्टौ सात्विक भावा सात्विक गुणा, अष्टौ स्थायी भावा, पुनश्च त्रयस्त्रिंशत् व्यभिचारिणः। सर्वान् आहत्य एकोनपञ्चाशदमीः भावा। अधुना यदि एतेषां योजनं कुर्मः तर्हि आहत्य एते एकोनपञ्चाशत् भावाः भवन्ति। एकोनपञ्चाशत् अर्थात् 50तः एकम् ऊनः। एकोनपञ्चाशत् इत्यस्य भिन्नतया यदि उल्लेखं वयं कुर्मः तर्हि भविष्यति ऊनपञ्चाशत् अथवा नवचत्वारिंशत्। तर्हि पर्यायरूपेण एते सर्वेपि 49 इत्यस्य बोधकाः सन्ति। नवचत्वारिंशत्, ऊनपञ्चाशत् अथवा एकोनपञ्चाशत्। अत्र एकोनपञ्चाशत् इति उक्तमस्ति। तर्हि एकोनपञ्चाशदमीः भावाः युक्त्या निबद्धा परिपोषयन्ति। यदि नाटककाराः सन्ति ते सम्यक् रूपेण योजनं न करिष्यन्ति, युक्त्या न करिष्यन्ति, युक्तिपूर्वकं के भावाः केन प्रकारेण कुत्र योजनीयाः, यदि तेषां सर्वेषां योजनं ते न करिष्यन्ति तदापि रसस्य प्रतीतिः भवितुं नार्हति। अत एव उक्तमस्ति युक्त्या निबद्धा भावाः परिपोषयन्ति रसम्, एते परिपोषयन्ति, रसानां परिपोषणं कुर्वन्ति। पुनश्च आलस्य मौघ्र्यं मरणं जुगुप्सा तस्याश्रयाद्वैतविरुद्धमिष्टम्। आलस्यम्, औघ्र्यम् उग्रता, मरणं, जुगुप्सा, एते चत्वारः भावाः अत्र उक्ताः सन्ति। तस्याश्रय अद्वैत विरुद्धमिष्टम्। एतेषां सर्वेषां भिन्नतया विरुद्धम् इष्टम्। एते सर्वेपि भावाः आवश्यकता नास्ति तर्हि एतेषामपि
प्रतिपादनं न भवेत्। यदि शृङ्गाररसः अस्ति तत्र आलस्यम् औक्र्यं जुगुप्सा मरणमपि वस्तुतः मरणविषये यत्र कुत्रापि उक्तमस्ति यत् मरणभावस्य उल्लेखः भवेत् परन्तु मरणं न भवेत्। तर्हि मरणस्य प्रदर्शनं तत्र न भवेत्, इत्थं शृङ्गारस्य भवेत्। तर्हि एतेषाम् आलस्यम् औक्र्यं मरणं जुगुप्सा इत्येतेषां भावानां तत्र ये किं सन्ति विरुद्धानि सन्ति। तर्हि विरुद्धभावानां प्रयोगः न करणीयः। अत एव उपरि उक्तमस्ति यत् एते भावाः युक्त्या निबद्धाः, युक्तिपूर्वकम् एतेषां निबन्धनं नाट्यकारैः करणीयमस्ति। पुनः पश्यामः, ये सत्त्वजा स्थायिर एव चाष्टौ, ये सत्त्वगुणाः अष्ट भवन्ति ते पुनश्च स्थायिनः अष्ट भवन्ति, ते अपुनश्च व्यभिचारिणः त्रयस्त्रिंशत् भवन्ति, ते इत्थं सर्वेषां समाहारेण एकोनपञ्चाशदमीः भावा एते नवचत्वारिंशत् ये भावाः भवन्ति तैः तान् युक्त्या निबध्य, ते युक्त्या निबद्धाः भवेयुः। यदा युक्त्या निबद्धाः भवन्ति तदा एव रसस्य एते परिपोषणं कुर्वन्ति। अतएव पुनः अग्रे उक्तमस्ति यत् इत्थमपि न भवेत्, यत् तेषां यद्यपि उक्तमस्ति यत् त्रयस्त्रिंशत् व्यभिचारी भावाः भवन्ति अथवा एते सात्विक भावाः एते स्थायी भावाः सन्ति। स्थायी भावानां विषये अहम् उक्तवान् आसम् यत् स्थायी भावाः अपि आवश्यकतायां सत्यां व्यभिचारी भावतां प्राप्नुवन्ति। यदि अष्टौ एव वयं रसाः सन्ति इति स्वीकुर्मः तदा एकस्य रसस्य कृते एकः स्थायी भावः आगतः, परन्तु अन्ये ये सप्त स्थायी भावाः सन्ति ते तत्र व्यभिचारी भावरूपी। इत्थम् एतेषां सर्वेषां युक्त्या निबन्धनं यदा भविष्यति तदा एव रसस्य परिपोषणं जायते इति। परन्तु तत्रैव उक्तमस्ति यत् इत्थं स्थितिः न भवेत् यत् आलस्यम् औक्र्यं मरणं जुगुप्सा इत्यादि भावाः तेषां विरुद्धा ये भावाः सन्ति तेषां प्रतिपादनं तत्र न भवेत् इति। भवतु एतावत् अनेन प्रकारेण कथम् एतेषां सर्वेषां संयोजनं नाटककारैः करणीयम् इति तस्य विवेचनं जातमस्ति। अत्र शृङ्गाररसस्य विवेचनं जायते, अत एव शृङ्गाररसस्य भेदाः कति भवन्ति इति अत्र उच्यते। अयोगो विप्रयोगश्च संभोगश्चेति सत्रिधा, एषः शृङ्गारस्य त्रैविध्यं स्वीकरोति। यद्यपि सामान्यतया वयं जानीमः यत् संयोग शृङ्गारः, विप्रयोग शृङ्गारः अथवा संभोग शृङ्गारः, विप्रलम्ब शृङ्गारश्च भवति, परन्तु एषः त्रैविध्यं प्रतिपादयति, तस्य प्रतिपादनं करिष्यति। केन प्रकारेण सः कथयति अयोगः विप्रयोगश्च संभोगश्चेति सत्रिधा। शृङ्गाररसः त्रिधा अस्ति। केन केन प्रकारेण? तर्हि अयोगः अस्ति, विप्रयोगः अस्ति, संभोगश्च अस्ति। संभोगः एव संयोगः इति कथ्यते। तर्हि संयोगः अयोगः विप्रयोगश्च। अधुना अग्रे एतेषां विवेचनं भविष्यति। तत्र अयोगोऽनुरागेऽपि नवयोरेकचित्तयोः पारतन्त्रेण दैवाद्वा विप्रकर्षादशक्तमः। भवतु एतावदेव अद्य भवेत्।
यदि कोऽपि प्रश्नः स्यात् तर्हि प्रश्नः भवेत् अथवा एतस्मिन् विषये अन्येपि प्रश्नाः ये सन्ति मनसि ते भवेयुः। जी प्रणमामि आचार्य। कथयतु। आचार्य अहं वदन्नस्मि अत्र ये सत्त्वजाः अष्टगुणाः भवन्ति पुनश्च अस्थायीभावः अष्टः परन्तु अहं चिन्तयामि यदा शान्तोऽपि नवमो रसः यदि स्वीकुर्मश्चेत् एकस्य वृद्धिः भवति तर्हि 50 अहम् उक्तवान् यत् अत्र धनञ्जयः किं कथयति धनञ्जयः कथयति यत् शान्तरसः नाट्येषु न भवेत् दशरूपकं किमस्ति नाट्यशास्त्रम् अस्ति अतएव नाट्यशास्त्रदृष्ट्या एषः कथयति यत् अष्टौ एव रसाः भवन्ति अतएव 49 भावाः भविष्यन्ति 49 भावाः एव भविष्यन्ति इत्यस्य वर्णनं अनेन कृतमस्ति अतएव शान्तरसः तस्य उल्लेखः अनेन कृतः परन्तु शान्तरसः नाट्येषु न भवेत् अपितु काव्येषु भवेत् परन्तु अत्र तु वयं नाट्यशास्त्रं पठामः। आम् एकः महोदय अस्य एव सन्दर्भे प्रश्नः अस्ति यदा शान्तरसस्य स्थायीभावः निर्वेदः अस्ति तो निर्वेदः यदि स्थायी भावः अस्ति तत्र व्यभिचारी भावः यत्र भवति निर्वेदः प्रथमः अतएव तु अनेन यत् समः स्थायी भावः अस्ति समः स्थायी भावः वेदः स्थायी भावः या भवेत् इत्यस्मिन् विषये शास्त्रकारेषु मतवैभिन्यम् अस्ति केचन कथयन्ति यत् निर्वेदः स्थायी भावः भवेत् केचन कथयन्ति यत् समः स्थायी भावः भवेत् परन्तु धनञ्जयः तु स्पष्टतया प्रतिपादयति यत् समः स्थायी भावः अस्ति शान्तरसस्य पुनश्च यदि अहमपि चिन्तयामि यत् समः स्थायी भावः भवेत् अथवा निर्वेदः स्थायी भावः भवेत् तर्हि अहमपि एतस्मिन्नेव पक्षे अस्मि यत् समः एव स्थायी भावः भवेत् अन्यथा तत्र समस्या अपि आगमिष्यति तर्हि निर्वेदः व्यभिचारी भावे रूपेण उक्तमस्ति सर्वैः शास्त्रकारैः उक्तमस्ति तर्हि कथं 33 भावाः भविष्यन्ति एक भिन्नः अपि विषयः अस्ति यत् निर्वेदः यः भवति तत्र किं भवति निर्वेदं सः प्राप्नोति यः वैराग्य भावं प्राप्नोति परन्तु शमः यः प्राप्नोति शान्तता भवति तत्र किमस्ति एतस्मिन् विषये अत्र उक्तमस्ति यत् मैत्री करुणा मुदिता उपेक्षा इत्यादयः भावाः तर्हि मैत्री मुदिता उपेक्षा इत्यादयः भावाः ये सन्ति ते भावाः तु कस्यापि मनसि भवितुमर्हन्ति तर्हि एते भावाः रूपेण सन्ति अतएव शमः एव शान्तरसस्य स्थायी भावः भवेत् इति अहमपि एतस्मिन्नेव पक्षे अस्मि यदि किञ्चित् भिन्नतया ये चिन्तयन्ति यथा ये कथितवन्तः सन्ति यत् निर्वेदः स्थायी भावः भवेत् तेपि निश्चयेन स्वमतं स्थापितवन्तः स्युः परन्तु मम मनसि मम स्मरणे एते विषयाः अधुना न सन्ति परन्तु अहं यथा चिन्तयामि यत् शमः एव शान्तरसस्य स्थायी भावः भवेत् समीचीनम् आचार्य समीचीनम् अन्येषां मनसि यदि कोऽपि भावः अन्यः अस्ति सः वदेत् मम मनसि अपि एतादृशी विचारः आगच्छति यदा किम् स्थायी भावः तो स्थायी रूपेण भवति निर्वेद व्यभिचारी भावः गच्छति आगच्छति तर्हि कथं तत्र तिष्ठति परन्तु एते ज्येष्ठाः आचार्याः चिन्तितवन्तः नहीं निर्वेदः यदि स्थायी भावः भविष्यति तर्हि तु स्थायी भावः निर्वेदः यदि अस्ति कस्यापि मनसि तदा सः निर्वेदः स्थायी रूपेण भविष्यति तस्मिन् समये शृङ्गाररसस्य वीररसस्य अद्भुतरसस्य उत्पत्तिः कथं भविष्यति परन्तु यदि
शमः भविष्यति, शमः भवति तदा अन्येपि रसाः तत्र मनसि भवितुम् अर्हन्ति इति मम अभिप्रायः अस्ति। समीचीनम्। अन्यः कोऽपि? कस्यापि मनसि कोऽपि? नमो नमः महोदय। सुबोध। नमो नमः महोदय, सुबोधः अस्मि। अहमपि चिन्तयामि यत् यदि निर्वेदः स्थायीभावः भवति तदा सान्त्रस्य प्राप्ति किं प्रकारेण भविष्यति? भविष्यति एव न। यतोहि यदा वैराग्यं प्राप्तिं भवति तदा सः रसोत्पत्ति विषये चिन्तयति एव न। तो सान्त्रस्य अनुभूति कदा भविष्यति? वैराग्यम् आगतं तर्हि वैराग्ये आगते सः कथं प्रतिपादयिष्यति, तस्य मनसि कः भावः आगच्छति, तस्य प्रतिपादनं कथं भविष्यति। अत एव निर्वेदः शान्तरसस्य स्थायी भावः अस्ति इति ये उक्तवन्तः सन्ति तेषां तर्कः भवेत्। ते यत् उक्तवन्तः सन्ति ते उक्तवन्तः, परन्तु अहं तु मन्ये यत् शमः एव शान्तरसस्य स्थायी भावः भवेत्। महोदयः, तर्हि यस्य वैराग्यं यः वैराग्यं प्राप्नोति, यस्य वैरागी भवति, सः वयं यथा चिन्तयामः, सः स्वयं ब्रह्मणः साक्षात्कारं करोति। ब्रह्म एव रसः, रसस्वरूपः, रसो वैसः इति कथितं। तर्हि कथं न ये यत् भवति समः निर्वेदः, निर्वेदः कथं न अस्थायी भावरूपेण भविष्यति? मम मनसि अपि बहुकालपर्यन्तम् आसीत् यत् शास्त्रकारैः रसो वैसः तत्र अस्ति उपनिषदि, तत्र रसो वैसः इत्यत्र भिन्नतया तत्र विवेचनमस्ति, परन्तु अस्माकं ये रसवादिनः सन्ति ते उक्तवन्तः सन्ति यत् अत्र रसो वैसः इत्यत्र ब्रह्म यः अस्ति स एव रसरूपः अस्ति। परन्तु शास्त्रकारैः कुत्रापि नोक्तमस्ति यत् ब्रह्म एव रसः अस्ति। यद्यपि ब्राह्मरसं केचन उक्तवन्तः सन्ति, परन्तु शास्त्रकारैः उक्तमस्ति यत् ब्रह्मानन्द स्वाद सहोदरः। तेन उक्तवन्तः सन्ति यत् ब्रह्म प्राप्तिः अस्ति रसः। ते उक्तवन्तः सन्ति यत् यथा ब्रह्मानन्द प्राप्तिः भवति तादृशः एव आस्वादः भवति रसस्य। अर्थात् ब्रह्म प्राप्ति रसः नास्ति, अपितु ब्रह्मानन्द सहोदरः अस्ति। अतएव मम मनसि अपि एषः भावः बहु पूर्वम् आगतम् आसीत् यत् तर्हि ब्रह्म प्राप्तिः यथा भवति तथैव स, परन्तु तथैव अस्ति, तादृशः आनन्दः अत्रापि भवति, परन्तु ब्रह्म प्राप्तिः तेन न भवति इति शास्त्रकाराः उक्तवन्तः सन्ति। अतएव रसेषु यः आनन्दः आगच्छति सः ब्रह्मानन्दवत् अस्ति, परन्तु ब्रह्मानन्दः नास्ति। अस्तु महोदय, तर्हि यदा कोऽपि ब्रह्मणः साक्षात्कारं करोति तदा तस्य मनसि आत्मनि वा किं स्वयं रसवत् प्रतीयते तस्य आत्मनि, तर्हि सः रसस्य अनुभूतिं करोति। तर्हि तस्य यथा वयं जानीमः यत् अस्थायी भावः एव रसः, तर्हि तदा तस्य आत्मनि कः भावः? यदा ब्रह्म प्राप्तिं करोति तदा किम् आगत्य कथयिष्यति यत् पप्पू महोदय अहं ब्रह्म पदं प्राप्तवान् अस्मि। महोदय,
सः तु अनुभूतिं करिष्यति यत् अहम् आनन्दितः तर्हि तस्य आनन्दस्य यथा प्रतीतिः जाता तस्य वर्णनं सः अत्र आगत्य न करिष्यति। सः तु ब्रह्मपदं प्राप्तवान् तदा सः अत्र आगत्य तस्य विवेचनं न करिष्यति। अथैव ब्रह्मपदं यदा कोऽपि प्राप्नोति तस्य वर्णनं सः कदापि न करोति। यथा साइनाइट इत्यस्य कीदृशः रसः भवति अस्य विवेचनम् अधुना पर्यन्तं न जातमस्ति। तथैव ब्रह्म यदि कोऽपि प्राप्नोति तदा तस्य मनसि कीदृशः आनन्दः जायते अस्य विवेचनं वेदांत दर्शने अस्ति। अस्माभिः पठितमपि वेदान्तसारे। परन्तु सः भावः यः अस्ति तस्य विवेचनं केवलं क्रियते कल्पना रूपेण अस्ति यत् इत्थं ब्रह्मानन्दस्य प्राप्तिः जायते, परन्तु तस्य आस्वादः कीदृशः भवति अस्य विवेचनं नास्ति। महोदय, अन्य रसे तो वयम् आनन्दः साक्षात् स्वीकुर्मः, परन्तु यदा निर्वेदः आगच्छति साक्षात् कथम् आनन्दः भवति इति तु अनन्तरे पुनर्जन्म भवति। अन्तरस्य स्थायी भावः न भवेत् इति यत् अहं कथयामि। अथवा यदि निर्वेदः स्थायी भावः भविष्यति तदा तु तस्य विवेचनमेव भवितुं नार्हति। महोदयः, अहं वदन् अस्मि यत् वयं तु वयं जानीमः यत् निर्वेदरूपेण वयं कोऽपि प्राप्तुं न शक्नुमः इति, किन्तु यः कोऽपि प्राप्नोति तस्य चिन्तनं कृत्वा वयं चिन्तयितुं तु शक्नुमः यत् सः यदि शान्तरसं यदा सः ब्रह्मपदं प्राप्तवान् तर्हि तस्य मनसि आत्मनि वा कः भावः आगतः? सः कथयति किं यत् भवान् चिन्तनं न करोतु, चिन्तनं करोतु, परन्तु सः किं तस्य मनसि किं कः भावः आगतः सः भावः तु भवान् न ज्ञातवान्। चिन्तनं करोतु यत् एतादृशः भावः तस्य मनसि सम्भवतः अभविष्यत्, परन्तु सः न कथितवान् अस्ति, सः स्वयं न वर्णयति। अतएव यदि कोऽपि ब्रह्मपदं प्राप्नोति सः न कथयति, वेदांत दर्शनमपि न प्रतिपादयति। तत्र सः वेदांत दर्शने अपि उच्यते यत् इत्थं भवति, परन्तु कः दृष्टवान् अस्ति? कोऽपि। अस्तु महोदय। महोदय, वयम् आनन्दस्य अनुभूतिः तु वयं कुर्मः, शान्तरसे अपि आनन्दस्य अनुभूतिः कुर्मः, परन्तु तस्मिन् समये निर्वेदः अपि न भवति। अनुभूतिः तु कुर्मः। तत्र अतएव उक्तमस्ति ब्रह्मानन्द सहोदरः। निर्वेदः न भवति, आनन्दं तु आगच्छति। आनन्दः आगच्छति, आनन्दः तत्र भवति, परन्तु तस्मिन् आनन्दे ब्रह्मानन्द प्राप्तिवत् आनन्दः अस्ति, परन्तु ब्रह्मानन्दः नास्ति। ब्रह्मानन्द स्वाद सहोदर इत्येव शास्त्रकाराः कथयन्ति। अभवत्? आं महोदय। चिन्तनस्य सुबोधः किञ्चित् वक्तुम् इच्छति किम्? आं महोदय, तदेव वदामि यत् यदा निर्वेदः भवति तदा किं भवति, वैराग्यः भवति। वैराग्यः भवति तदा भवति यत् किमपि यदि आनन्दम् आगमिष्यति अपि तर्हि तस्य विषये तस्य चिन्तनम् एव नास्ति। यदा चिन्तनम् एव नास्ति तर्हि तस्य अनुभवं केन प्रकारेण भविष्यति? सत्यम्, अनुभवं भविष्यति एव न। किन्तु यदि समस्थायी भावः भवति, अनुभवः तु भविष्यति, अनुभवः भविष्यति, किन्तु तस्य अनुभवस्य किन्तु महोदय, रसस्य अनुभूतेः कृते चिन्तनस्य आवश्यकता तु न भवति, सः तु आत्मनि भवति। चिन्तनस्य बुद्धेः तत्र आवश्यकता एव नास्ति, अनुभूतिः भवति आत्मनि।
तर्हि आत्मनि चिन्तनं बुद्धेः प्रयोगः एव न भवेत्, तदा एव रसस्य अनुभूतिः भविष्यति। वस्तुतः अतः एव अभिनवगुप्तेन महारसः इति स्थापितः अस्ति, यत् रसस्य भेदाः भवितुं नार्हन्ति। महारसः एव भवति। रसः भिन्न भिन्न रूपेण शृङ्गारः वीरः करुणः इत्यादि नास्ति। रसः तु एकः आनन्दः अस्ति यस्य विवेचनं कर्तुं न शक्यते इति अभिनवगुप्तः अत एव कथयति। इत्थं बहवः सिद्धान्ताः सन्ति, तेषां सर्वेषां क्रमशः यदा भवन्तः अध्ययनं करिष्यन्ति तदा विषयः आगमिष्यति यत् किं केन प्रकारेण एते सर्वम् उक्तवन्तः सन्ति इति। अस्तु, आं महोदय। भवतु, समयः तु अतिवाहितः, शान्तिपाठः भवेत्। आं करोमि महोदय, इदानीं सा नास्ति अत्र। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यः नमो नमः। प्रणमामि महोदय। प्रणामः। श्वः मिलामः। नमो नमः महोदय। प्रणमामि सर। नमः। प्रणमामि सर। श्वः मिलामः। आचार्य, प्रणमामि आचार्य।